यत् प्रज्ञान यत् प्रज्ञान यत् प्रज्ञान यत् प्रज्ञान यत् प्रज्ञान यत् प्रज्ञान मुतचेतो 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 यत् प्रज्ञानमुतचेतो यत् प्रज्ञानमुतचेतो यत् प्रज्ञानमुतचेतो यत् प्रज्ञानमुतचेतो यत् प्रज्ञानमुतचेतो यत् प्रज्ञानमुतचेतो धृतिश्च यज् धृतिश्च यज् धृतिश्च यज् धृतिश्च यज् धृतिश्च यज् धृतिश्च यज् ज्योतिरन्तरमृतम् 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 प्रजासु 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 यत् प्रज्ञानमुतचेतो धृतिश्च यज् यत् प्रज्ञानमुतचेतो धृतिश्च यज् ज्योतिरन्तरमृतम् प्रजासु ज्योतिरन्तरमृतम् प्रजासु यत् प्रज्ञानमुतचेतो धृतिश्च यज्ज्योतिरन्तरमृतम् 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 प्रजासु यस्मान्नरिते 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 किञ्चन कर्म क्रियते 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 यस्मान्नरिते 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 किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे। तन्मे मनः शिवसङ्कल्पमस्तु। यस्मान्न ऋते किञ्चन कर्म क्रियते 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 तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासो। यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु। यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु। यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। सुषारथिरश्वानि वयम्। सुषारथिरश्वानि वयम्। सुषारथिरश्वानि वयम्। सुषारथिरश्वानि वयम्। सुषारथिरश्वानि वयम्। सुषारथिरश्वानि वयम्। मनुष्यान् मे नियुते। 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 पशुभिर्वाजिनीवान्। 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 सुषारथिरश्वानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान्। सुषारथिरश्वानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान्। सुषारथिरश्वानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान्। सुषारथिरश्वानि वयं मनुष्यान् मे नियुते। पशुभिर्वाजिनीवान्। सुशारदिरश्वानि वयं मनुष्यान्मे नियुते पशुभिर्वाजिनीवान्। सुशारथिरश्वानि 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 वयं मनुष्यान्मे नियुते पशुभिर्वाजिनीवान्। हृत्प्रविष्टै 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 यदचरै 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 यविष्ठन् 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 यदचरै यविष्ठन् यदचरै यविष्ठन् यदचरै यविष्ठन् यदचरै यविष्ठन् हृत्प्रविष्टै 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 यदचरै यविष्ठन्। तन्मे मनः शिवसङ्कल्पमस्तु। तन्मे मनः शिवसङ्कल्पमस्तु। हृत्प्रविष्टै यदचरै यविष्ठन् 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 तन्मे मनः शिवसङ्कल्पमस्तु। हृत्प्रविष्टं यदचरं यविष्ठं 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 तन्मे मनः शिवसङ्कल्पमस्तु। सुषारसिरश्वानि वयं मनुष्यान्मे नियुते पशुभिर्वाजिनीवान्। हृत्प्रविष्टं यदचरं यविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। तुषारतिरश्वानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान्। हृत्प्रविष्टं यदचरं यविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। सुषारतिरश्वानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान्। हृत्प्रविष्टं यदचरं यविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः साम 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 यजुगुंसि यस्मिन् प्रतिष्ठा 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 रशनाभा विभारा आह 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 रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः साम यजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभारा आह। यस्मिन् ऋचः सामयजोगुंसि यस्मिन् प्रतिष्ठा रशना भाविभाराः। यस्मिन् ऋचः सामयजोगुंसि यस्मिन् प्रतिष्ठा रशना भाविभाराः। यस्मिन् ऋचः सामयजोगुंसि यस्मिन् प्रतिष्ठा रशना भाविभाराः। यस्मिग्गश्चित्तगुम्। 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 सर्वमोतं प्रजानान्। सर्वमोतं प्रजानान्। सर्वमोतं प्रजानान्। सर्वमोतं प्रजानान्। सर्वमोतं प्रजानान्। सर्वमोतं प्रजानान्। यस्मिग्गश्चित्तगुं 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 सर्वमोतं प्रजानान्। तन्मे मनः शिवसङ्कल्पमस्तु। तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानान् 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 तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयजोगुंसि यस्मिन् प्रतिष्ठा रशना भाविभाराः। यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयजोगुंसि यस्मिन् प्रतिष्ठा रशना भाविभाराः। यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयजोगुंसि यस्मिन् प्रतिष्ठा रशना भाविभाराः। यस्मिद्गश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु। यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। सुषारविरष्टानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान्। प्रविष्टै यदचरैयविष्टं तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचस्तामयजोगुंषि यस्मिन् प्रतिष्ठा रशनाभाविभारा आह। यस्मिद्गश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु। यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। तुषारतिरश्वानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान्। हृत्प्रविष्टं यदचरं तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयजोगुंषि यस्मिन् प्रतिष्ठा रशनाभाविभारा। यस्मिद्गश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु। यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। सुषारधिरश्वानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान्। हृत्प्रविष्टं यदचरं यविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचस्सामयजोगुंसि यस्मिन् प्रतिष्ठा रशनाभाविभारा आह। यस्मिद्गश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम्। येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति। यत्सम्मितं मनः सञ्चरन्ति तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्म आन्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथे सुधीराः। यदपूर्वं यक्षमन्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु। यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। सुषारविरष्टानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान्। प्रविष्टै यदचरं यविष्टं तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचस्तामयजोगुंषि यस्मिन् प्रतिष्ठा रशनाभाविभारा आह। यस्मिद्गश्चित्तगुं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम्। येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति। यत्सम्मितं मनः सञ्चरन्ति तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विततेषु धीराः। यदपूर्वं यक्षमन्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु। यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। तुषारतिरश्वानि वयं मनुष्यान्। पशुभिर्वाजिनीवान्। हृत्प्रविष्टं यदचरं यविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयजुगुंषि यस्मिन् प्रतिष्ठा रशनाभा विभारा। यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम्। येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति। यत्संमितं मनः सञ्चरन्ति तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदतेषु धीराः। यदपूर्वै यक्षमन्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यत्प्रज्ञानमुदचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु। यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। सुषारभिरश्वानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान्। हृत्प्रविष्टं यदचरं यविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामयजुगुंसि यस्मिन् प्रतिष्ठा रशनाभा विभाराः। यस्मिग्गश्चित्तकं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु।